सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। प्रशस्तः मार्गः। कदाचित् कस्यचित् भिक्षोः मनसि सन्देहाः आगताः। जीवः नाम कः? सः शरीररूपः उत शरीरातिरिक्तः? जगत् शाश्वतम् उत अशाश्वतम्? जगत् अनादि उत अनन्तम्? तथागतः मृत्युम् अतीत्य तिष्ठति उत मृत्योः अधीनतया? मृत्युं जेतुं किं कोऽपि शक्नुयात्? इत्येवम्। सः बुद्धं दृष्ट्वा स्वस्य सर्वान् अपि प्रश्नान् तस्य पुरतः उपास्थापयत्। किन्तु बुद्धः तान् श्रुत्वा मन्दहासमात्रं प्राकटयत्, न तु उत्तरं किमपि अवदत्। अतः क्षणं विरम्य भिक्षुः अवदत्, एतादृशाः प्रश्नाः असकृत् मां पीडयन्ति। यदि एतादृशानाम् उत्तरं मया अत्रापि न प्राप्येत तर्हि किमेतन भिक्षुजीवनेन? इतः अपि लौकिकजीवनमेव वरम्। अतः लौकिकजीवनं प्रत्येव गमिष्यामि अहम्। तदा बुद्धः मन्दहासपूर्वकम् अपृच्छत्, बन्धो, सङ्गम् आगतवतां सर्वेषां प्रश्नानां समाधानम् अत्र उच्यते इति मया कदाचिदपि उक्तं किम्? न, तथा तु भवता न उक्तं। कश्चित् विषयुक्तेन बाणेन विद्धः इति चिन्त्यताम्। तदवसरे तस्य बन्धुमित्रादिभिः किं क्रियेत? आदौ ते तं वैद्यसमीपं नयेयुः। भिक्षुः अवदत्, बाणप्रयोक्तुः नाम किं? तस्य जातिः का? सः किं वर्णीयः? कीदृशः बाणः तेन प्रयुक्तः? धनुः कीदृशम् आसीत्? तत् लोहनिर्मितम् उत काष्ठनिर्मितम्? बाणाग्रे स्थितं विषं कीदृशम्? बाणस्य पुङ्गः कस्य पक्षिणः? इत्यादीनां प्रश्नानाम् उत्तराणि यावत् न प्राप्येरन् तावत् अहं चिकित्सां प्राप्तुं न इच्छामि इति बाणप्रहारं प्राप्तवान् यदि वदेत् तर्हि तस्य का गतिः भवेत्? मरणं भवेत्। तादृशं वचनं कोऽपि बुद्धिमान् न वदेत्। भिक्षुः अवदत्, बन्धो, जीवस्य सत्ता न वादम् अवलम्बते। जगतः उत्पत्तिः तु आसीत् एव। अतः एव ततः दुःखः प्राप्यते। तस्य निवारणाय अहं मार्गं जानामि, तमेव मार्गं सर्वान् उपदिशामि च। भवन् मनसि आगतानां प्रश्नानाम् उत्तरं भवता गच्छतकालेन गुरुमुखात् ग्रन्थाध्ययनात् वा प्राप्येत। तर्कमार्गः अन्यः, निर्वाणमार्गः अन्यः एव। निर्वाणमार्गस्य उपदेशमात्रं मम कर्तव्यम् इति अबोधयत् बुद्धः। प्राप्तविवेकः भिक्षुः भक्त्या तं नमस्कृत्य ततः निर्गतवान्।